ॐ सहस्रशीर्षा पुरुषसहस्राक्ष सहस्रपाद स भूमिं विश्वतो वृत्वाद्यतिष्ठदशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावास्य महिमा दोज्यायां च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदे पुरुषपादोऽस्येह भवत्पुनः तदो विश्वं व्यक्रामत्साजननशने अपि तस्माद्विराड जायत विराजो अधिपुरुषः स जातो अद्य ऋजत पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदा वसन्तो अस्यासीदाज्यं ग्रीष्म इत्मशरद्भिः तं यज्ञं बर्हिः प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षयच्छये तस्माद्यज्ञात् सर्वबुधसम्भृतं वृषदाज्यं पशूनां च ग्रेवायव्यानारण्यां ग्राम्याचये तस्माद्यज्ञात् सर्वबहुधर्जसामान्यज्ञरे छन्दान्यज्ञरे तस्माद्यस्तस्माद्जायत तस्मादश्वा जायन्त एकेजो भयादतः गावो हजज्ञरे तस्मादस्माज्जाता जावयाः यत्पुरुषं यदुःखतिधा व्यकल्पयन् मुखङ्गिमाचिगौ बाहुका उरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरुददस्य यद्वैशपद्भ्यां शूद्रो अजायत चन्द्रमा जातचक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यो समवर्तत पद्भ्यां भूमिर्दिश्रोत्राददा लोकाम् अकल्पयन् सप्तास्यासन् परिदयस्त्रीसप्तसमिदकृताः देवाय दिज्ञन्तन्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवासानि धर्माणि प्रथमान्यासन् ते हनागं महिमानसजन्त यत्र पूर्वे साध्या सन्ति देवाः ॐ हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतसृजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्णां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपाहये श्रीर्मादेवीर्युर्गां कांसोऽस्मितां हिरण्यप्रागारामार्द्राञ्ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह बाहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणोमि आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपेतुमां देवतः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामरां जयतां लक्ष्मीर्नाशयाम्यहम् आभोतिमसमृद्धिं च सर्वान्निर्मद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां ग्रीष्णीम् ईश्वरीं सर्वभूतानां तामिह भावये श्रियं मनसः काममापूतिं वाचसत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूतमयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि जिक्रीदव समे गृहे नीच देवी मातरं श्रियं वासय मे कुले आर्द्रां यत्कर्णी यज्ञीं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्णीमिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो ममावह
तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभो दिङ्गावो दास्योश्वान् विन्देयं पुरुषानहं या लक्ष्मी सिन्धुसम्भवा भूतधेनो परावसुः पद्मा विश्वावसु देवी तदा नो जुर्दां गृहं यशुचिप्रयतो भूत्वा जुहूयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामसततं जपेद पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मधराय दाक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे यन्मे भजति पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामां च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवेरतं प्रजानां भजति माता आयुष्मं तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्विनाः वैनादेय सोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनाः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेद सरसिजनिलये सरोजहस्ते धवळतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीदमह्यं चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमैश्वरीं चन्द्रसूर्याग्निसङ्गाशा महालक्ष्मीरुपास्महे वर्षं तु देवि बावरि दिवो अग्रस्य विद्युदाः रोहं तु सर्वबीजान्यव ब्रह्मद्विषो जहि विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दः कर्दमश्चैव जिक्लीदैव विश्रुतः ऋषयः श्रियपुत्रा च स्वयं श्रीर्देवी देवताः श्रीवर्जसमायुष्यमारोग्यमाविदाचुपमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यपापक्षुतपमर्त्यवः भयशोकमनस्तापान् नश्यन्तु मम सर्वदा ॐ हरिः ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेर्भावात् करोमि अद्य सकलं परस्मै नारायणायेति समर्पयामि। कुलदेवता